न जायते म्रियते वा कदाचित्, न जायते म्रियते वा कदाचित्, नायं भूत्वा भविता वा न भूयः, नायं भूत्वा भविता वा न भूयः, अजो नित्यः शाश्वतोऽयं पुराणो, अजो नित्यः शाश्वतोऽयं पुराणो, न हन्यते हन्यमाने शरीरे, न हन्यते हन्यमाने शरीरे, वासांसि जीर्णानि यथा विहाय, वासांसि जीर्णानि यथा विहाय, नवानि गृह्णाति नरोपराणि, नवानि गृह्णाति नरोपराणि, तथा शरीराणि विहाय जीर्णानि, तथा शरीराणि विहाय जीर्णानि, अन्यानि संयाति नवानि देहि, अन्यानि संयाति नवानि देहि, नैनं छिन्दन्ति शस्त्राणि, नैनं दहति पावकः, नैनं छिन्दन्ति शस्त्राणि, नैनं दहति पावकः, न चैनं क्लेदयन्त्यापो, न शोषयति मारुतः, न चैनं क्लेदयन्त्यापो, न शोषयति मारुतः, अच्छेद्योयमदाह्योयम् अक्लेद्यो शोष्य एव च, अक्लेद्योशोष्य एव च, नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः, नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः, अचिन्त्योऽयम् अविकार्योऽयमुच्यते, अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते, तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि, तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि,
జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మ మృతస్య చ జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మ మృతస్య చ తస్మాత్ పరిహార్యేర్థే నత్వం శోచితుమర్హసి తస్మాత్ పరిహార్యేర్థే నత్వం శోచితుమర్హసి నత్వం శోచితుమర్హసి. పాపమవాప్స్యసి తదో యుద్ధ
ಸಾಯ ಯುಜ್ಯಸ್ವ ನೈವಂ ಪಾಪಮವಾಪ್ಸ್ಯಸಿ. ಯೇಷಾ ತೇ ಭಿಹಿತಾ ಸಾಂಖ್ಯೇ ಬುದ್ಧಿರ್ಯೋಗೇ ತ್ವಿಮಾಂ ಶೃಣು. ಯೇಷಾ ತೇ ಭಿಹಿತಾ ಸಾಂಖ್ಯೇ ಬುದ್ಧಿರ್ಯೋಗೇ ತ್ವಿಮಾಂ ಶೃಣು. ಬುದ್ಧ್ಯಾ ಯುಕ್ತೋ ಯಯಾ ಪಾರ್ಥ ಕರ್ಮ ಬಂಧಂ ಪ್ರಹಾಸ್ಯಸಿ. ಬುದ್ಧ್ಯಾಯುಕ್ತೋ ಯಯಾ ಪಾರ್ಥ ಕರ್ಮ ಬಂಧಂ ಪ್ರಹಾಸ್ಯಸಿ. ನೇಹಾಭಿಕ್ರಮನಾಶೋಸ್ತಿ ಪ್ರತ್ಯವಾಯೋ ನ ವಿದ್ಯತೆ. ನೇಹಾಭಿಕ್ರಮನಾಶೋಸ್ತಿ ಪ್ರತ್ಯವಾಯೋ ನ ವಿದ್ಯತೆ. ಸ್ವಲ್ಪಂ ಅಪ್ಯಸ್ಯ ಧರ್ಮಸ್ಯ ತ್ರಾಯತೆ ಮಹತೋ ಭಯಾತ್. ಸ್ವಲ್ಪಂ ಅಪ್ಯಸ್ಯ ಧರ್ಮಸ್ಯ ತ್ರಾಯತೆ ಮಹತೋ ಭಯಾತ್. ತ್ರೈಗುಣ್ಯ ವಿಷಯ ವೇದ ನಿಸ್ತ್ರೈಗುಣ್ಯೋ ಭವಾರ್ಜುನ. ತ್ರೈಗುಣ್ಯ ವಿಷಯ ವೇದ ನಿಸ್ತ್ರೈಗುಣ್ಯೋ ಭವಾರ್ಜುನ. ನಿರ್ದ್ವಂದ್ವೋ ನಿತ್ಯಸತ್ವಸ್ಥು ನಿರ್ಯೋಗಕ್ಷೇಮ ಆತ್ಮವಾನ್. ನಿರ್ದ್ವಂದ್ವೋ ನಿತ್ಯಸತ್ವಸ್ಥು ನಿರ್ಯೋಗಕ್ಷೇಮ ಆತ್ಮವಾನ್. ಕರ್ಮಣ್ಯವಾಧಿಕಾರಸ್ತೆ ಮಾಫಲೇಶು ಕದಾಚನ. ಕರ್ಮಣ್ಯವಾಧಿಕಾರಸ್ತೆ ಮಾಫಲೇಶು ಕದಾಚನ. ಮಾ ಕರ್ಮ ಫಲಹೇತುರ್ಭುಃ ಮಾ ತೇ ಸಂಗೋಸ್ತ್ವ ಕರ್ಮಣಿ. ಮಾ ಕರ್ಮ ಫಲಹೇತುರ್ಭುಃ ಮಾ ತೇ ಸಂಗೋಸ್ತ್ವ ಕರ್ಮಣಿ. ಕರ್ಮಾಣಿ ಸಂಗಂ ತ್ಯಕ್ತ್ವಾ ಧನಂಜಯ. ಯೋಗಸ್ಥ ಕುರು ಕರ್ಮಾಣಿ ಸಂಗಂ ತ್ಯಕ್ತ್ವಾ ಧನಂಜಯ. ಸಿದ್ಧ್ಯ ಸಿದ್ಧ್ಯೋ ಸಮೋ ಭೂತ್ವಾ ಸಮತ್ವಂ ಯೋಗ ಉಚ್ಯತೆ. ಸಿದ್ಧ್ಯ ಸಿದ್ಧ್ಯೋ ಸಮೋ ಭೂತ್ವಾ ಸಮತ್ವಂ ಯೋಗ ಉಚ್ಯತೆ. ಬುದ್ಧಿಯುಕ್ತೋ
जहातीह उभे सुकृत दुष्कृते बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ताहि फलं त्यक्त्वा मनीषिणः कर्मजं बुद्धियुक्ताहि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्धासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च तदा गन्धासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्नाते यदा स्थास्यति निश्चल श्रुति विप्रतिपन्नाते यदा स्थास्यति निश्चल समाधावचल बुद्धिस्तदा योगमवाप्स्यसि योगमवाप्स्यसि स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधीः किं प्रभाषेत किमासीत व्रजेत किम् प्रजाहाति यदा कामान् सर्वान् पार्थ मनोगतान् प्रजाहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते विघ्नमनाः सुखेषु विगतस्पृहः दुःखेष्वनुद्विग्नमनाः
विघ्नमनाः सुखेषु विगतस्पृहः वीतराग भयक्रोधः स्थितधीर्मुनिरुच्यते वीतराग भयक्रोधः स्थितधीर्मुनिरुच्यते मुनिरुच्यते सर्वत्र नभिस्नेहः यः सर्वत्र नभिस्नेहः तत्तत् प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्र नभिस्नेहः तत्तत् प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्ग्लानीव सर्वशः यदा संहरते चायं कूर्मोऽङ्ग्लानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते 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 यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषु पजायते
ध्यायतो विषयान् पुंसः संगस्तेषु पजायते संगात् संजायते कामः कामात् क्रोधो भिजायते संगात् संजायते कामः कामात् क्रोधो भिजायते अभिजायते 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 सम्मोहः सम्मोहात् स्मृति विभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति क्रोधात् भवति सम्मोहः सम्मोहात् स्मृति विभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैः विधेयात्मा प्रसादमधिगच्छति आत्मवश्यैः विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्त्यस्य कुतः सुखम् नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरता
யன்மனோனு விதியதே இந்திரியாணாம் ஹி சரதாம் யன்மனோனு விதியதே தத்ஸ்ய ஹரதி ப்ரஜ்ஞா வாயுன்னாவமிவாம்பசி தத்ஸ்ய ஹரதி ப்ரஜ்ஞா வாயுர்நாவமிவாம்பசி. தஸ்மாத்யஸ்ய மஹாபாஹோ நிக்ரஹீதானி சர்வஶஃ. தஸ்மாத்யஸ்ய மஹாபாஹோ நிக்ரஹீதானி சர்வஶஃ. இந்த்ரியாணி இந்த்ரியார்த்தேப்யஃ தஸ்ய ப்ரஜ்ஞா ப்ரதிஷ்டிதா. இந்த்ரியாணி இந்த்ரியார்த்தேப்யஃ தஸ்ய ப்ரஜ்ஞா ப்ரதிஷ்டிதா. சர்வபூதானாம் தஸ்யாம் ஜாக்ரதி சம்யமீ யஸ்யாம் ஜாக்ரதி பூதானி சானிஷா பஷ்யதோ முனேஹ. யானிஷா சர்வபூதானாம் தஸ்யாம் ஜாக்ரதி சம்யமீ யஸ்யாம் ஜாக்ரதி பூதானி சானிஷா பஷ்யதோ முனேஹ. ஆபூர்யமாணமசல பிரதிஷ்டம் சமுத்ரமாபஹ ப்ரவிசந்தி யத்வத். ஆபூர்யமாணமசல பிரதிஷ்டம் சமுத்ரமாபஹ ப்ரவிசந்தி யத்வத் தத்வத் காமாயம் ப்ரவிசந்தி சர்வே சசாந்தி மாப்னோதி ந காம காமி. தத்வத் காமாயம் ப்ரவிசந்தி சர்வே சசாந்தி மாப்னோதி ந காம காமி. விஹாய காமான்ய சர்வான் பூமாச்சரதி நிஸ்ப்ருஹ. விஹாய காமான்ய சர்வான் பூமாச்சரதி நிஸ்ப்ருஹ. நிர்மமோ நிரஹங்காரஹ சசாந்திம் அதிகச்சதி. நிர்மமோ நிரஹங்காரஹ சசாந்திம் அதிகச்சதி. ஏஷா ப்ராஹ்மீ ஸ்திதிஹ பார்த்த நைனா ப்ராப்ய விமுஹ்யதி. ஸ்தித்வாஸ்யாமந்தகாலேபி ப்ரஹ்ம நிர்வாணம் ருச்சதி. ஏவம்
ಸತತ ಯುಕ್ತಾಯೇ ಭಕ್ತಾಸ್ತ್ವಾಂ ಪರ್ಯುಭಾಸತೆ ಏವಂ ಸತತ ಯುಕ್ತಾಯೇ ಭಕ್ತಾಸ್ತ್ವಾಂ ಪರ್ಯುಭಾಸತೆ ಯೇ ಚಾಪ್ಯಕ್ಷರಮವ್ಯಕ್ತಂ ತೇಷಾಂ ಕೇ ಯೋಗ ವಿತ್ತಮಾಹ ಶ್ರದ್ಧಯಾ ಪರಯೋಪೇತಾಃ ತೇ ಮೇ ಯುಕ್ತತಮಾ ಮತಾಃ ಮಯ್ಯಾವೇಶ್ಯ ಮನೋ ಯೇ ಮಾ ನಿತ್ಯಯುಕ್ತಾ ಉಪಾಸತೇ ಶ್ರದ್ಧಯಾ ಪರಯೋಪೇತಾಃ ತೇ ಮೇ ಯುಕ್ತತಮಾಮತ ಯೇ ತ್ವಕ್ಷರಂ ಅನಿರ್ದೇಶ್ಯಂ ಅವ್ಯಕ್ತಂ ಪರ್ಯುಪಾಸತೆ ಯೇ ತ್ವಕ್ಷರಂ ಅನಿರ್ದೇಶ್ಯಂ ಅವ್ಯಕ್ತಂ ಪರ್ಯುಪಾಸತೆ ಸರ್ವತ್ರಕಂ ಅಚಿಂತ್ಯಂ ಚ ಕೂಟಸ್ಥಂ ಅಚಲಂ ಧ್ರುವಂ ಸರ್ವತ್ರಕಂ ಅಚಿಂತ್ಯಂ ಚ ಕೂಟಸ್ಥಂ ಅಚಲಂ ಧ್ರುವಂ ಸಂನಿಯಮೇಂದ್ರಿಯಗ್ರಾಮಂ ಸರ್ವತ್ರ ಸಮಬುದ್ಧಯಃ ತೇ ಪ್ರಾಪ್ನುವಂತಿ ಮಾಮೇವ ಸರ್ವಭೂತಹಿತೇರತಃ ಸಂನಿಯಮೇಂದ್ರಿಯಗ್ರಾಮಂ ಸರ್ವತ್ರ ಸಮಬುದ್ಧಯಃ ತೇ ಪ್ರಾಪ್ನುವಂತಿ ಮಾಮೇವ ಸರ್ವಭೂತಹಿತೇರತಃ ಚೇತಸಾ ಕ್ಲೇಶೋಧಿಗತರಸ್ತೇಶ ಅವ್ಯಕ್ತ ಸಕ್ತ ಚೇತಸಾ ಅವ್ಯಕ್ತಾಹಿ ಗತಿರ್ ದುಃಖಂ ದೇಹವದ್ಭಿರ್ ಅವಾಪ್ಯತೆ ಅವ್ಯಕ್ತಾಹಿ ಗತಿರ್ ದುಃಖಂ ಅವಾಪ್ಯತೆ
सर्वाणि कर्माणि मयि सन्न्यस्यमत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते ये तु सर्वाणि कर्माणि मयि सन्न्यस्यमत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते अहं समुद्धर्ता मृत्यु संसार सागरात् तेषां अहं समुद्धर्ता मृत्यु संसार सागरात् भवामि नचिरात् पार्थ भवामि नचिरात् पार्थ मय्यावेशित चेतसा मय्यावेशित चेतसा मय्येव मन आधत्स्व मयि बुद्धिं निवेशय मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो माम् इच्छाप्तुं धनञ्जय अभ्यासयोगेन ततो माम् इच्छाप्तुं धनञ्जय माम् इच्छाप्तुं धनञ्जय माम् इच्छाप्तुं धनञ्जय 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 अभ्यासे अपि असमर्थो असि मत्कर्म परमो भव अभ्यासे अपि असमर्थो असि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि
मदर्थमपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अवाप्स्यसि। अथैतदपि असक्तोऽसि कर्तुं मध्योगम् आश्रितः सर्वकर्म फलत्यागम् ततः कुरु यतात्मवान्। अथैतदपि असक्तोऽसि कर्तुं मध्योगम् आश्रितः सर्वकर्म फलत्यागम् ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानम् अभ्यास ज्ञानाध्यानम् विशिष्यते। श्रेयो हि ज्ञानम् अभ्यास ज्ञानाध्यानम् विशिष्यते। ध्यानात् कर्म फल त्यागास्त्यागात् शान्तिरनन्तरम्। ध्यानात् कर्म फल त्यागास् त्यागाच्छान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रकरुणयैव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी। अद्वेष्टा सर्वभूतानां मैत्रकरुणयैव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः। मय्यर्पितमनोबुद्धिः यो मे भक्तः समे प्रियः समे प्रियः समे प्रिय। यस्मान्
ద్విజతే లోకో లోకానో ద్విజతే చయ యస్మానో ద్విజతే లోకో లోకానో ద్విజతే చయ హర్షామర్షభయోద్వేగైః ముక్తోయః స చ మే ప్రియః హర్షామర్షభయోద్వేగైః ముక్తోయః స చ మే ప్రియః అనపేక్ష శుచిర్దక్ష ఉదాసీనో గతవ్యథ అనపేక్ష శుచిర్దక్ష ఉదాసీనో గతవ్యథ సర్వారంభ పరిత్యాగి యో మద్భక్తః సమే ప్రియః సర్వారంభ పరిత్యాగి యో మద్భక్తః సమే ప్రియః శుభాశుభ పరిత్యాగి భక్తిమాన్యః సమే ప్రియః శుభాశుభ పరిత్యాగి భక్తిమాన్యః సమే ప్రియః సమే ప్రియః సమే ప్రియః సమః శత్రౌ చ మిత్రే చ తథా మానాపమానయోః సమః శత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః సమసంగ వివర్జితః అనికేతః స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః తుల్యనిందా
स्तुतिर्मौनी संतुष्टो येन केनचित् अनिकेतः स्थिरमतिः भक्तिमान् मे प्रियो नरः धर्म्यामृतमिदं यथोक्तं पर्युपासते ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धधानामत्परमा भक्तास्ते अतीव मे प्रियाः श्रद्धधानामत् परमा भक्तास्ते अतीव मे प्रियाः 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 अधशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् ऊर्ध्वमूलम् अधशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालः गुणप्रवृद्धा विषयप्रवालः अधश्च मूलानि अनुसन्ततानि अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नातो न चादिर् न च संप्रदिष्ट न रूपमस्येह तथोपलभ्यते नातो न चादिर् न च संप्रदिष्ट अश्वत्थमेनम् सुविरूढमूलम् अश्वत्थमेनम् सुविरूढमूलम् असङ्गशस्त्रेण
दृढेन चित्त्वा असङ्गशस्त्रेण दृढेन चित्त्वा ततः पदं तत् परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः ततः पदं तत् परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रबद्धि यतः प्रवृत्तिः प्रसृता पुराणि तमेव चाद्यं पुरुषं प्रबद्धि यतः प्रवृत्तिः प्रसृता पुराणि निर्माणमोह जितसङ्गदोष अध्यात्मनित्याय विनिवृत्तकामाः निर्माणमोह जितसङ्गदोष अध्यात्मनित्याय विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसञ्जैः द्वन्द्वैर्विमुक्ताः सुखदुःखसञ्जैः गच्छन्त्यमूढाः पदमव्ययं तत् गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम यद्गत्वा न निवर्तन्ते तद्धाम परमं मम परमं मम परमं मम परमं मम षष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति यच्चाप्युत्क्रामदीश्वरः शरीरं यदवाप्नोति यच्चाप्युत्क्रामदीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्
గృహిత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. రసనం ఘ్రాణమేవ చ శ్రోత్రం చక్షుః స్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్ఠాయ మనశ్చాయం విషయానుపసేవతే అధిష్ఠాయ మనశ్చాయం విషయానుపసేవతే. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢా నాను పశ్యంతి పశ్యంతి జ్ఞానచక్షుషః విమూఢా నాను పశ్యంతి పశ్యంతి జ్ఞానచక్షుషః. యతంతో యోగినశ్చైనం పశ్యంతి ఆత్మాని అవస్థితం యతంతో యోగినశ్చైనం పశ్యంతి ఆత్మాని అవస్థితం యతంతోపి అకృతాత్మానో నైనం పశ్యంత్యచేతసః యతంతోపి అకృతాత్మానో నైనం పశ్యంత్యచేతసః. ఆదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నో తత్తేజో విద్ధి మామకం. ఆదిత్యగతం తేజో జగద్భాసయతే అఖిలం చంద్రమసి యచ్చాగ్నో తత్తేజో విద్ధి మామకం. దామావిశ్య చ భూతాని ధారాయామ్యగమోజసా కామావిశ్య చ భూతాని ధారాయామ్యగమోజసా ఉష్ణామి చ ఔషధీ సర్వాక సోమో భూత్వా రసాత్మకః. ఉష్ణామి చ ఔషధీ సర్వాక సోమో భూత్వా రసాత్మకః. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః.
అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం సర్వస్య చాహం హృది సన్నివిష్టో మత్తః స్మృతిః జ్ఞానం అపోహనం చ సర్వస్య చాహం హృది సన్నివిష్టో మత్తః స్మృతిః జ్ఞానం అపోహనం చ వేదైశ్చ సర్వైః అహమేవ వేద్యో వేదాంతకృద్ వేదవిదేవ చాహం వేదైశ్చ సర్వైః అహమేవ వేద్యో వేదాంతకృద్ వేదవిదేవ చాహం పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్యై వ్యయైశ్వరః యో లోకత్రయమావిశ్య బిభర్త్యై వ్యయైశ్వరః యస్మాత్ క్షరమతీతోహం అక్షరాత్ అపి చోత్తమః యస్మాత్ క్షరమతీతోహం అక్షరాత్ అపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథితః పురుషోత్తమః అతోస్మి లోకే వేదే చ ప్రథితః పురుషోత్తమః జానాతి పురుషోత్తమం
ससर्वविद भजति मां ससर्वविद भजति मां सर्वभावेन भारत सर्वभावेन भारत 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 इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत भारत